सिद्धतापसः दयया सरस्वती उपास्वा इति उक्तम्। कदाचित् पाठान्तरमस्ति कालिकाम् उपास्वा इत्यपि, अतः एव कालिका कालिदासः कालिदासः भवति उपासनां कृतवान् इत्यपि अस्ति। कारणं प्रमाणं नास्ति, एतस्याः कथायाः कुत्रापि प्रमाणं नास्ति। चलनचित्रमस्ति, तत्रापि एवमेव उक्तवन्तः, बाल्ये अस्मान् पाठितवन्तः गुरवः, एतादृशी एका वदन्ति अस्ति वस्तुतः प्रमाणं किमपि नास्ति। अस्तु नाम सः तत्र गतवान्, देवालये उपविष्टवान्, भगवतीं भगवतीं प्रति प्रार्थनां कृतवान्, अत्यन्तनिष्ठया श्रद्धया भक्त्या च प्रार्थितवान्। भगवती प्रत्यक्षे तदानीं तस्य मुखतः आगतं, माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुलवाग्विलासां महेन्द्रनीलद्युतिकोमलाङ्गीं मतङ्गकन्यां मनसा स्मरामि। कलावतंसेकुचोन्नते कुङ्कुमरागशोणे कुण्डरेक्षुपाशाङ्कुचपुष्पबाणहस्ते नमस्ते जगदेकमातः मातामरकतस्या मा मातङ्गी मधुशालिनी कल्याणी कदम्बवनवासिनी। जय मातङ्गतनये जय लीलोत्पलद्युते जय सङ्गीतरसिके जय लीलासुतप्रिये जय जगज्जननी सुधासमुद्रान्तरजन्मणि द्वीपसम्भ्रूण बिल्वाटदीपद्यकल्पद्रुमाकल्पकादम्बकान्तारवासप्रिये पुत्रिवासप्रिये सादरारब्धसङ्गीतसम्भावनाशब्द अनन्तरं तस्य मुखतः कथम् आगच्छति इति न जाने। इदानीं भवन्तं दृष्ट्वा भवतः दृष्ट्वा मम कथम् आगच्छति, तदेव भवत्याः कृपा अस्ति, मम संस्कृतमातुः कृपा अस्ति, गुरोः कृपा। अतः एवं सः साक्षात् वदन् आसीत्। अन्यदपि एका कथा, सन्यापि एका कथा अस्ति, तस्याः तस्य मुखतः कालिदासस्य मुखतः सपदि चेटी भवन्ति किल खेटी कदम्बवनपाटीशुनाधिपटलि कोटीरचारुतरकोटिमणि किरणकोटीकरञ्चितपदा पाटीरगन्धिकुचाटी कवित्वपरिपाटी मुदाधिपसुता घोटीकुलादधिकटाटी मुदारमुखवीटीरसेन तनुताम् प्रतिशापायुधत्रिदिवसोपानधूलिचरण पापापहस्वमनुजापानुलीन जनतापापनोदविनुता। दशश्लोकाः सर्वाः सर्वे श्लोकाः मया पठ्यते, रघुवंशस्य किञ्चित् मात्रं वा पठनीयं भवति। अतः एतादृशं सः उक्तवान्, भगवत्याः कृपां प्राप्तवान्, महाकविर्भूत्वा सः गृहं प्रति आगतवान्। किं कुर्मः, अमेरिकादेशे तु आवश्यकता नास्ति, कारणं सर्वेषां सकाशे किमपि कापि सङ्ख्या भवति, अथवा तत्र सङ्ख्यायाः उपरि नोदनं भवति, अथवा कार्ड् भवति, अथवा प्रत्येकस्य कुञ्चिका भवति। सत्यं खलु? एतत् शक्यते वा? कदाचित् अनन्तरकाले शक्यते, परन्तु इदानीं तु मया किं करणीयम्? इदानीं गृहं गत्वा ताडनं करोमि, ओपन् द डोर्, दरवाजा खोलो, दारुगडा, कस्यापि भाषायां वक्तव्यं खलु? पदद्वयं द्वारम् उद्घाटयामि, परन्तु कालिदासः द्वारमनावृतकवाटम् उद्घाटय इति वदति, द्वारमनावृतकवाटम् उद्घाटय इति श्रुत्वा सः बहु सन्तुष्टः भवति। किम् इति ज्ञायते, अस्ति कश्चित् वाग्विशेषः इति मुखात् निस्सरति। वाक्विशेषः सन्दर्भः इति कारणेन अहं वदन् अस्मि। किञ्चित् पञ्चनिमेषेषु वयं रघुवंशे प्रविशामः एतस्य वाक्यस्य करणे। तदनन्तरं कालिदासमहाकविः अन्तः प्रविष्टवान्, अनन्तरं काव्यस्य लेखनस्य आरम्भं कृतवान्, परन्तु तत् वाक्ये विद्यमानपद अनुगुणम् आरम्भं कृतवान्। प्रारम्भपदं किम् विशेषः इत्यत्र प्रारम्भपदम् अस्ति। प्रकाशन नाम कश्चन राक्षसः महत् तपः कृत्वा भगवता वरं प्राप्तवान्, मदोन्मत्तः सर्वत्र आक्रमणं कुर्वन् आसीत्, देवाः सर्वेपि भीताः। तर्हि तं मारयितुं कः शक्तः इत्युक्ते जगत्पिता परमेश्वरः हिमवद्धपुत्री पार्वती, तयोः द्वयोः विवाहः भवति चेत् तयोः द्वयोः सङ्गमेन पुत्रस्य सम्भवः भवति, कुमारसम्भवः, स एव कुमारस्वामिरूपि संहारं करोति। तादृशस्य कथा अस्ति महाकाव्ये रचितवान्। तत्र कुमारसम्भवमहाकाव्ये अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नामनगाधिराजः पूर्वापरौ सोयविधिविगाह्य स्थितप्रगृह्यायुवमानदण्डः इति प्रप्रथमश्लोकः। वर्णनं कुर्वन्
सः प्रारम्भं कृतवान् अस्त्युत्तरस्याम् अस्ति उत्तरस्याम् इति प्रथमवाक्यं किं वाक्ये प्रथमपदं किम् अस्ति कुमारसम्भवमहाकाव्यस्य प्रथमपदं तद् अस्ति अस्तु नाम पार्श्वे स्थापयति द्वितीयपदं किं कश्चित् कुबेरस्य समीपे अहं किञ्चित् संक्षेपणे वदामि समयाभावात् कश्चित् इति द्वितीयपदं कुबेरः इति वयं जानीमः कुबेरं कथं न जानीमः समीपे कश्चन हेममाली नाम यक्षः कार्यं कुर्वन् अस्ति उद्योगं करोति विवाहः जातः विवाहार्थं किञ्चित् एकसप्ताहं यावत् विरामं स्वीकृतवान् स्यात् सर्वत्र वेरणादिकम् अभवत् पेन्सिल्वेनिया गतवान् वा केलिफोर्निया सिलिकान् वेली कुत्रापि गतवान् स्यात् सर्वं समाप्य पुनः उद्योगे प्रवेष्टव्यम् अनन्तरम् उद्योगस्य उद्योगधर्मः निर्वर्तव्यः वा सम्यक् परन्तु उद्योगधर्मः सम्यक् न कृतः कार्यम् इत्यादिकं तत् प्रारम्भं करोमि चेत् पुनः अस्माकं समयः गच्छति अतः केवलम् उद्योगस्य धर्मस्य भङ्गः जातः कुबेरः तं यक्षं दत्तवान् एकवर्षं यावत् भार्यावियोगं प्राप्य बहुदूरे रामगिरि आश्रमेषु कुत्रापि महापर्वते पर्वतस्य उपरि पततु इति तिष्ठतु इति तर्हि एतेन किं करणीयं समाप्यते सार्धनवादने समाप्यते यदि एकादशवादनं भवति गृहजनाः गीताः भवन्ति तेषाम् अतः परन्तु अस्माकं सविधे यन्त्रमस्ति इति कारणतया दूरवाणीं कुर्मः टेक्स्ट् कुर्मः मेसेज् कुर्मः सन्देशं प्रेषयामः एतानि यन्त्राणि न आसन् दूरवाण्यः चलवाण्यः न आसन् अथवा वयं वक्तुं शक्नुमः कृपया लक्ष्मीनारायण महोदय भवान् तत्र गत्वा गमनसमये किञ्चित् मम गृहं गच्छतु एवं करोतु एवं गच्छतु एवं गच्छतु तत्र एकं बृहत् वाल् वाल् मार्च् भवति ततः दक्षिणतया वर्तनं करोतु तत्र एकत् महावृक्षः दृश्यते अत्र सर्वत्र वृक्षाः सन्ति परन्तु तत्र जनाः बहवः भवन्ति पुनः एवं किञ्चित् अग्रे गच्छतु तत्र एक स्टार्बक्स् इति भवति एवं गच्छतु इति वदामः सङ्केतम् उक्त्वा मम गृहं गत्वा कृपया एवं वदतु अस्मिन् दिने आरात्रौ आगन्तुं न शक्नोति अथवा विलम्बेन आगच्छति इति वक्तव्यं नाम सन्देशः प्रेषणीयः न शक्तं मनुष्यद्वारा प्रेषणीयं प्राणिना परन्तु कोऽपि नास्ति निर्जनम् अस्ति कोऽपि नास्ति अनन्यगतिके सः किं करणीयम् इति चिन्तयन् आसीत् आसीत् एवं चिन्तनम् आरब्धवान् पर्वतस्य उपरि आसीत् अतः चिन्तने किञ्चित् एवं कृतवान् उपरि मेघाः दृष्टे भवान् मम स्नेहः स्नेहितः मम मित्रमस्ति अतः मम कृते साहाय्यं करोतु इति मेघद्वारा सन्देशं प्रेषितवान् तदेव मेघसन्देशं तस्य काव्यस्य प्रथमश्लोकः वर्तते कश्चित्तान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेन अस्तङ्गवितमहिमा वर्षभोग्येण भर्तुः जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं श्रमेषु अद्भुतश्लोकः तत्र पञ्चमश्लोकः भवति किमर्थं मेघद्वारा सन्देशं प्रेषयति इदानीमहं प्रेषयितुं शक्नोमि भवान् भवती अथवा भवान् मां प्रेषयितुं शक्नोति परन्तु आसनं प्रेषयितुं शक्नुमः वा प्रेषयितुं शक्नुमः वा कार्यानं प्रेषयितुं शक्नुमः वा तत्र चैतन्यमस्ति वा प्राणाः सन्ति वा जीवमस्ति वा आत्मा अस्ति वा बुद्धिः अस्ति वा कथमेवं कृतवान् इति विषये केवलम् एकस्य श्लोकस्य अर्थम् उक्त्वा अग्रे गच्छामि अग्रे इतः परं किञ्चित् गमनं नास्ति रघुवंशः अतः अन्यथा न चिन्तयतु किञ्चित् जानीमः इति धूमज्योतिः सलिलमरुतां सन्निपातः क्वमेघः सैन्स् धूमज्योतिसलिलमरुतां सन्निपातः मेघः भवति मेघे जलमस्ति वा न वा धूलिः अस्ति वा न वा प्रकाशः अस्ति वा न सर्वमस्ति तादृशमेघः केन प्रेषणीयः सन्देशादाः क्वपटुकरणैः प्राणिभिः प्रापणीयाः जानाति वा यक्षः न जानाति वा जानाति परन्तु इत्यौत्सुक्या अपरिगणयन् गुह्यकस्तं ययाचे इति जानन्नपि सः याचनां करोति मेघस्य याचनां करोति किमर्थम्
इत्युक्ते कामार्ता हि प्रकृति कृपण चेतना चेतनेषु कामार्ता कामं नाम इच्छा का इच्छा पत्नी द्रष्टव्या देशः प्रेषणीयः पत्न्या सह गन्तव्यं गृहं गन्तव्यम् इति इच्छा यदा भवति अस्मिन् चैतन्यम् अस्ति चैतन्यम् अस्ति कदाचित् कश्चन प्रियः प्रियस्याः करवस्त्रं स्थापयति केशान् स्थापयति अथवा सूचीं स्थापयति यत्किमपि सामान्यं भवति तत्र किमस्ति कामार्ता हि प्रकृति कृपण चेतनेषु अत एव मेघं याचितवान् अस्तु नाम मेघद्वारा सन्देशं प्रेषितवान् पर्याप्तं न वयं चिन्तयामः किं कालिदासः प्रेयः प्रियः प्रेयस्याः कृते मेघद्वारा सन्देशं प्रेषितवान् तत्र ऐतेन अहं पूर्वम् उक्तवान् खलु मम गृहं कथं गन्तव्यम् इत्यत्र तर्हि कालिदासः मेघसन्देशद्वारा अखण्डभारतस्य स्वरूपम् अस्माकं पुरतः स्थापितवान् भवान् गमनसमये तत्र एकं पर्वतं पश्यति अद्भुतपर्वतं पर्वतस्य वर्णनं करोति किञ्चित् अग्रे गच्छतु एका नदी प्रवहति नद्याः विषयं वर्तते किञ्चित् अग्रे गच्छतु तत्र एवम् अस्ति तस्य सुन्दरत्वं वर्णयित्वा वदति द्रष्टुं तत्र वासं कर्तुं परन्तु मम सन्देशः दातव्यः अतः कृपया मा तिष्ठतु भवान् शीघ्रं गच्छतु इति वदतु नाम आहत्य अस्माकम् अखण्डभारतस्य भारतदेशे विद्यमानपर्वतानि पर्वताः तथैव समुद्राः तदेव सामान्यजनानां जीवनविधानं भौगोलिकपरिस्थितयः सर्वविषयाः वर्णितः सर्वे विषयाः तादृश अद्भुतखण्डकाव्यमस्ति मेघसन्देशं तृतीयः अस्ति वाक् इति वाक् इति इदानीं वयं अस्माकं विषये आगतवन्तः वागर्थाविव संवृत्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति आरम्भं करोति रघुवंशे महाकाव्यस्य तत्र विद्यते वाक् इति पदं रघुवंशमहाकाव्यस्य इदानीं वयं प्रायशः दश श्लोकान् समापयामः अधिकं तत्र एका रीतिः अस्ति किमर्थम् एते श्लोकाः उच्यन्ते इति अनन्तरं वदामि महर्षिणा वाल्मीकिना श्रीमद् रामायणं विरचितं चतुर्विंशतिसहस्रश्लोकात्मकं सप्तकाण्डात्मकं रामायणं विरचितं तथामेव कालिदासमहाकविः स्वीकृतवान् नूतना कथा नास्ति परन्तु रघुवंशकाव्यस्य कथा वाल्मीकिरामायणे अस्ति आमेव कथां कालिदासः स्वीकृतवान् कुत्रचित् लघु लघु भेदाः सन्ति भेदाः नाम किम् इत्युक्ते वंशक्रमं तु वयं पश्यामः चेत् तत्र एका रीतिः भवति अत्र एका रीतिः भवति तावदेव अथवा कुत्रचित् वर्णनविषये भवति कथाभङ्गः न भवति रसभङ्गः न भवति एषः तु नियमः अस्ति उदाहरणतः रामस्य पिता कः दशरथः दशरथस्य पिता कः अजः अजस्य पिता कः रघु रघोः पिता कः दिलीपः महाकाव्यस्य परन्तु रामायणे किञ्चित् भेदः भवति लघुभेदः अजः एव अजस्य पिता रघुः न भवति तत्र अन्यः भवति अन्यः भवति किञ्चित् तत्र अनन्तरं चिन्तयामः इदानीं सन्दर्भः न कारणम् अस्माभिः किञ्चित् मात्रं गमनात् पूर्वं रघुवंशस्य किञ्चित् ज्ञातव्यमिति कारणतया अहं वदन्नस्मि अस्तु नाम पर्यटनं स्वीकृतवान् तत्र कारणं बहवः सन्ति सगरात् पूर्वमपि सन्ति सगरस्य पुत्रः असमञ्जः असमञ्जस्य पुत्रः अंशुमान् अंशुमतः पुत्रः दिलीप भगीरथः भगीरथस्य पुत्रः दिलीपः दिलीप एवम् एवं रीत्या वर्तते परन्तु कालिदासः रघुवंशमहाकाव्ये दिलीपराजातः आरम्भं कृतवान् दिलीपः इति राजा अस्ति दिलीपस्य पुत्रः रघुः रघोः पुत्रः अजः अजः अजस्य पुत्रः दशरथः दशरथस्य पुत्रः रामः रामस्य पुत्रः लवः कुशः अपि अस्ति कुशः ज्येष्ठः प्रमति इति प्रमद्वर अतिथिः अतिथेः पुत्रः एवम् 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 अस्ति अग्निवर्णः आहत्य त्रयोविंशति राज्ञा वर्णनं कृतवान् राजानः
कः दिलीपः अन्तिमः कः अग्निवर्णः किञ्चित् तत्र संस्कारसंसारादिकम् अनन्तरं तत्र वंशनाशनम् इत्यादिकं भवति अग्निवर्णेन समाप्यते एतादृश बृहत् काव्यं लिखितवान् बृहत् काव्यम् एकोनविंशति सर्गात्मकं काव्यं रचितवान् अत्यन्तसर्वश्लोकाः वक्तुं शक्नुमः वयं संस्कृताध्ययनं कुर्वन्तः वयं रघुवंशमहाकाव्यम् अवश्यं पठामः निमेषद्वये इतोपि किञ्चित् वर्तते तत् समापयामि इतोपि एकं काव्यं रचितवान् वसन्त ग्रीष्म वर्ष शरत् हेमन्त शिशिर ऋतवः सन्ति षण्णां ऋतूनां वर्णनं कुर्वन् काव्यं रचितवान् तत्र खण्डकाव्यद्वयं ऋतुसंहारः मेघसन्देशं कुमारसम्भवम् एवमेव नाटकत्रयं रचितवान् अभिज्ञानशाकुन्तलं महाभारतान्तर्गतकथां शकुन्तलोपाख्यानम् इति अस्ति तत्रापि गजप्रवेशः इति दूर्वासशापवृत्तान्तः इति लघु लघु परिवर्तनानि कुर्वन् अभिज्ञानशाकुन्तलं रचितवान् काव्येषु नाटकं रम्यं नाटकेषु शकुन्तला तत्रापि च चतुर्थोऽङ्कः तत्र श्लोकचतुष्टयम् इति अभिज्ञानशाकुन्तलस्य माहात्म्यम् उच्यते जर्मनी देशीयः गेटे नाम पण्डितः सुखासने उपविश्य गृहे पठन् आसीत् अत्यन्तम् आनन्दम् अनुभवन् ओ वाट् ए ग्रेट् पोयट् कालिदासः इति वीथिषु आगत्य नृत्यं कृतवान् इति अस्मदीयज्येष्ठाः सर्वदा वदन्ति तादृश अद्भुतं नाटकं वर्तते विद्यालयशाकुन्तलम् मध्ये प्रचलितकथां स्वीकृत्य विक्रमोरुसीयम् इति अन्यनाटकमस्ति अन्यतमं नाटकं द्वितीयनाटकं मालविका अग्निमित्रयोः मध्ये तत्रापि आहत्य सम्पूर्णतया नाट्यशास्त्रं नाट्यशास्त्रस्य विषयः सङ्गीतशास्त्रस्य एवं तत्र बहूनि स्तोत्राणि सन्ति कालिदासेन विरचितानि त्रयं काव्यचतुष्टयं तत्र इदानीं वयं रघुवंशमहाकाव्यस्य आरम्भं कुर्मः काव्यं यत्किमपि कार्यस्य कार्यम् आरम्भं कुर्मः अस्माकं सम्प्रदायः वर्तते भगवतः पूजां कुर्मः गणपतिपूजाम् इति हरिद्रेण एकं विनायकस्य स्थापयामः वयमपि ध्येये प्रार्थनां कुर्मः ज्योतिप्रज्वलनं कुर्मः मङ्गलश्लोकः इति उच्यते देवतास्तुतिः देवतास्तुतिः भवति इदानीम् आदौ मया अद्य रघुवंशम् इति कारणेनैव अहं तत्र रामस्य श्लोकं न पठितवान् इष्टदेवम् अहं सर्वदा रामस्य विषये पठामि श्रीराम राम राम इति वदामि आपरामो वार्तारं दातारं सर्वसम्भरां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् इति यत्र कुत्रापि गच्छामः पठामः एव अतः तादृशस्य रघुवंशस्य प्रप्रथमश्लोकः कालिदासेन रचितः वागर्थाभिव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ अर्थमपि सरलभाषायां वदामि अनन्तरं वयं सर्वेपि अनुवदामः प्रथमं तु शृणुमः अत्र इष्टदेवः कालिदासस्य इष्टदेव कौ इति ज्ञायते पार्वती परमेश्वर कौ वन्दे पार्वती परमेश्वरौ वन्दे वन्दे नाम किं वन्दधातुः नमस्करोमि वन्दधातु तात्पर्यं वन्दे वन्दामहे वन्दामहे करोमि कयोः नमस्कारं करोमि परमेश्वरयोः पार्वतीपरमेश्वरौ कौ तौ कौ जगतः पितरौ पितरौ नाम एकपदमस्ति पितरौ नाम पितरौ इति एकशेषद्वन्द्वम् इति वदन्ति कदाचित् द्वौ स्तः परन्तु समासे एकपदमेव भवति उदाहरणे माता पिता माता च पिता च द्वन्द्वसमासे एकशेषद्वन्द्वम् एकमेव पदं भवति जाया च जाया नाम भार्या जाया च पतिश्च मिलित्वा दम्पती इति भवति पदं दृश्यते परन्तु दम्पती माता च पिता च पितरौ शुश्रूः पदनिला श्वशुरः फादरिन्ला मिलित्वा श्वश्रूः इति वदति शिवः जानन्ति शिवः शिवा शिवा नाम
हाँ अपर्णा पार्वती दुर्गा मृणाली चंडिकाम्बिका आर्या दाक्षायणी देव गिरिजा मेनकाम्बुजा उमा कात्यायनी गौरी काली हरिभवतीश्वरी रुद्राणि शिवा भवानी रुद्राणि सर्वमंगला एवं पार्वत्या शिवा शिवः च शिवा च मिलित्वा शिवौ एकशेषत्वम् इति वदति पितरौ पार्वती परमेश्वरौ वन्दे इतोपि कीदृशौ इत्युक्ते वाक् अर्थौ इव संपृक्तौ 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 शब्दस्य अर्थ आवश्यक अर्थं विना शब्दः उत्तमं भवति वा अर्थः उत्तमं भवति वा उत्तमः भवति वा नास्ति अतः शब्दार्थौ सर्वदा मिलित्वा एव भवन्ति वयमपि कदाचित् बाल्यकाले किमपि वदामः ज्येष्ठाः किं वदन्ति स्म हे अर्थमर्थं किं विना किं भाषणं करोति अर्धयुक्तं वदतु इति वदन्ति स्म सर्वासु भाषासु वर्तते अर्धयुक्तम् इति नाम शब्दं शब्दः अर्थः च शब्दार्थौ अर्थौ इव संपृक्तौ जगतः पितरौ पार्वती परमेश्वरौ नमस्कारं करोमि किमर्थम् इदानीम् अहं किं करोमि अहं नाम कालिदासः किं करोमि किं कर्तुम् इच्छामि रघुवंश महाकाव्यस्य लेखनं कर्तुम् इच्छामि तदर्थं किम् आवश्यकं पाकं करणीयं चेत् पदार्थानाम् आवश्यकता भवति समीकरणं करणीयं चेत् वस्त्राणाम् आवश्यकता भवति लेखनं करणीयं तथा वर्तते तथा लेखनार्थं किम् अपेक्षते शब्दार्थ ज्ञानमपेक्षते वागर्थ प्रतिपत्तये शब्दार्थ ज्ञानार्थं सम्पृक्तौ मिलितवन्तौ जगतः पितरौ पार्वती परमेश्वरौ अहं नमस्करोमि इति इष्टदेवता प्रार्थनां करोति ज्ञातवन्तः अस्तु अहं वदामि वागर्थाविव सम्पृक्तौ वागर्थाविव सम्पृक्तौ वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये वागर्थ प्रतिपत्तये वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे जगतः पितरौ वन्दे जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ पार्वती परमेश्वरौ तर्हि इष्टदेवता प्रार्थनां सर्वेषु पुस्तकेषु सर्वेषु ग्रन्थेषु मङ्गलश्लोकः वर्तते कदाचित् बाणस्य कादम्बर्यां मङ्गलश्लोकः नास्ति महोदय कादम्बरी इति महत् ग्रन्थः महान् ग्रन्थः वर्तते कालिदासस्य सार्ध एक पुटं भवति वन् अण्ड् आफ् पेज् वन् सेण्टेन्स् कुत्र आसीदशेषसमर्पच्छति शासनमाक्षासनोपर चतुर्थिमालामेखलायां भूः प्रतापदापानुरागामं समस्तसामर्थ्यकरकर्ता महर्षर्याणां हर्तकृतूनां प्रभोनगुणानां एवमेवं गच्छति तादृशमहाग्रन्थः वदन्ति कादम्बरीरसज्ञानाम् आहारोऽपि न रोचते इति कादम्बरीकाव्यस्य भवान् आरम्भं करोति पठने भवतः आहारः न रोचते आहारः अपि न आवश्यकः इति इदानीं नावश्यकम् अग्रे गच्छामि इदानीं द्वितीयश्लोके इष्टदेवता प्रार्थनां कृत्वा मङ्गलश्लोकरणकमलयोः कृत्वा आरम्भं कृतवान् अस्तु नाम इदानीं प्रार्थनां कृत्वा द्वितीयश्लोकमागच्छति सः यत् विनयं प्रदर्शयति पश्यतु विद्या ददाति विनयं पराकाष्ठार्थं विनयस्य एका सीमा वर्तते परन्तु कालिदासे वयं पूर्वम् आरम्भे उक्तं कविकुलगुरुः कालिदासः तादृशस्य कालिदासस्य विनयः द्वितीयश्लोके तृतीयश्लोके चतुर्थश्लोके वयं वसूर्यप्रभवो वंशः क्वचाल्पविषयामतिः तितीर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम् मम बुद्धिः कीदृशा इत्युक्ते अल्पविषयः अहं सम्यक् जानामि बहून् शास्त्रान् पठितवान् बहून् ग्रन्थान् पठितवान् इति आधुनिककाले मादृशाः वदन्ति एषः कालिदासमहाकविः वदति मम बुद्धिः कीदृशी कियती अस्ति अल्पविषयान् केवलम् अल्पविषयान् एव जानाति तादृश अहं कुत्र अस्मि स्वसूर्यप्रभवो वंशः
सूर्यवंशे उत्पन्ना राजानः कीदृशः मान्तः सूर्यवंश चंद्रवंश धर्मराजादयः चंद्रवंशे जातः संजातः रामादयः तर्हि सूर्यवंशे उत्पन्नानां राज्ञां चरितं कीदृशम् मतिः मम प्रयत्नः किं कः प्रयत्नः लेखनम् इति प्रयत्नः कथम् अस्ति इत्युक्ते समुद्रः अस्ति अट्लाण्टिक् समुद्रः अस्ति पसिफिक् समुद्रस्य पारं करणीयम् एक कुल्या अल्वा इति कुल्या अथवा सरः अथवा तडागः नदी नाव नौकायाम् उपविश्य एकं तत्र किं वदामः उडुपम् इति वदामः एकमेवं स्वीकृत्य एकः उपविश्य एवम् एवं करोति नौका गच्छति अस्तु नाम किञ्चित् कालानन्तरं पारं प्राप्तुं शक्नुमः पारम् एकस्य समुद्रस्य पारं गन्तव्यं द्रष्टव्यं तर्हि एकः नौकायाम् उपविश्य उडुपं स्वीकृत्य एवम् एवं कुर्वन् आसीत् तत् सुकरं वा दुष्करं वा दुष्करं एवं मे स्थितिः अस्ति नाम कथं साम्यं महासमुद्रं रघुवंशमहाकाव्यं लेखनं नौका उडुपेन अल्पविषयामतिः नाम सूर्यवंशे उत्पन्नानां राज्ञाम् इतिहासः चरितं जीवनविधानं सर्वश्रेष्ठमस्ति उत्कृष्टमस्ति उत्कृष्टस्य राज्ञा महाराजस्य रघुवंशराज्ञाम् इतिहासलेखनं कथम् अहं प्रविष्टः अहं सिद्धः अस्मि अस्ति इत्युक्ते एवमस्ति महासमुद्रस्य तरणार्थं नौकायाम् उपविश्य उडुपेन अहं तरामि इति सत्य अहमेव लेखितुं शक्नोमि एतत् कार्यं करणीयं चेत् अहमेव कर्तुं शक्नोमि तपः नास्ति अहङ्कारः नास्ति विनयेन उक्तवान् श्लोकः आगतः प्रभवो वंशः क्वचाल्पविषया मतिः दुस्तरं मोहात् उडुपेनास्मि सागरम् इतोपि मन्दः कवयश प्रार्थी गमिष्याम्यपहास्यताम् फले लोभानुद्बाहुरिव वामनः एकः महावृक्षः अस्ति वृक्षस्य शाखाः सन्ति अद्भुतफलानि सन्ति रसवन्तिफलानि सन्ति पक्वानि फलानि सन्ति परन्तु समस्या नाम एकः दीर्घः एवं दीर्घः बाहु तत्र प्रसार्य एवं तत्र फलानि स्वीकर्तुं शक्नोति तादृशसन्दर्भे एकः वामनः वामनः हस्तौ प्रसार्य फलं तत्र अस्ति हस्तौ प्रसार्य एवम् एवं करोति परिहासं करोति इदानीं मम स्थितिः अपि एवं मन्दः अहं मूढः अज्ञानी पूर्वतनकवयः वाल्मीकिव्यासादयः यां कीर्तिं प्राप्तवन्तः कीर्तिवन्तः ते कवयः तादृशीं कीर्तिम् अहं प्राप्तुम् इच्छामि एवं प्रांशु लभ्ये प्रांशु नाम दीर्घेण लभ्ये लभ्यमाने फले उपरि बाहू प्रसार्य वामनः इव एकः वामनः बाहू प्रसार्य फलानि प्राप्तुम् इच्छति तद्वत् अहमपि उत्तमतां राज्ञां चरितं लेखितुम् इच्छामि कवीनां ये प्राचीनकवयः वाल्मीकिव्यासादयः सन्ति तेषां तैः प्राप्तां यशं कथं शक्यते अतः मम स्थितिः एवम् अस्ति मन्दः अज्ञानी कवियशः
कवियः वाल्मीकिव्यास कीर्तिं प्रार्थी अहमपि प्रार्थयन् अहमपि तां प्राप्तं प्राप्तुम् इच्छामि. वयमेव वदामः खलु लक्ष्मीनारायणमहोदयः एल् फोर् पाठयत् एल् फोर् समापितवान् अहमपि एल् फोर् शान्तिभगिनी शान्तिव शान्तिभगिनी पाठयति शान्तिभगिनी बहु सम्यक् सम्भाषणं करोति अहमपि तत्र प्राप्तुम् इच्छामि. महोदयः अध्यक्षः अस्ति अहमपि आगामिकाले अध्यक्षः भवितुम् इच्छामि भवति खलु तर्हि महोदय जगत् अध्यक्षः भवति एकः अमेरिकाध्यक्षः कर्णाध्यक्षः एवं भवति जगति सर्वत्र संस्कृतभारत्याः परन्तु इदानीं कवियशः प्रार्थी आदयः यां कीर्तिं प्राप्तवन्तः तां कीर्तिम् इच्छन् अपहास्यताम् अथवा उपहास्यताम् कथमित्युक्ते एकः बाहू प्रसार्य कविश्याम्यपहास्यताम् साधु एव तत्र उपसर्गः इति वदति प्रांशु लभ्ये फले लोभात् उद्बाहुरिववामनः अहं जन्म प्राप्य स्वयं पठितवान् वा स्वयं ज्ञानं प्राप्तवान् वा नास्ति खलु ज्ञानं प्राप्तवान् खलु स्वामी विवेकानन्दः चिकागो नगरम् आगत्य तत्र भाषणं कृत्वा प्रपञ्चे यशः नाम कीर्तिं स्थापितवान् भारतदेशस्य इत्युक्ते पृष्ठतः कः अस्ति एषा रामकृष्णस्य वाणी इति सर्वदा वदति मम वाणी नास्ति सर्वदा शारदा मातुः अथवा रामकृष्णपरमहंसस्य वाणी इति वदति गुरोः इदानीमेव महोदयेन उक्तं गुरोः अतः नास्ति चेत् कथं वा भवति न सर्वं मम एव कष्टं मम एव इति वयं वक्तुं न शक्नुमः. इदानीं तद् वदति रघुवंशकाव्यं लेखितुम् अहं तथा कुत्र वर्तते वाल्मीकि इदानीम् उदाहरणतया अस्मिन् प्रकोष्ठे अस्माभिः सर्वैः आगतं सुलभतया आगतं वा बहु कष्टेन आगतं वा कथम् आगतवन्तः एवम् आगच्छन्ति वा अत्र का वर्तते भित्तिः वर्तते भित्तिं भित्त्वा वयम् आगतवन्तः वा अथवा शक्यते सरलतया आगच्छामः तत्र किं वर्तते द्वारं द्वारमस्ति चेत् सरलतया आगच्छामः. इदानीं मम काव्यलेखनार्थं सरलः वाक्द्वारम् अस्ति वाक्द्वारं वाल्मीकिः महर्षिः रामायणं रचितवान् तदेव अनेन अवयः काव्यप्रपञ्चे महिलाः वज्रहारं मणिहारं कण्ठस्य स्थापयन्ति परन्तु तत्र मणिहारं योजयितुं मणिहारं कर्तुं योजनार्थं सर्वमपेक्षा तत्र किं भवति यदि मणिः एवमेव भवति चेत् एवं गच्छति वा सूत्रं सूत्रं गन्तुं किम् आवश्यकं रन्ध्रः आवश्यकः वज्रं वज्रेण भिञ्जीयते इति वर्तते खलु अतः मणौ
वज्र समुत्कीर्णे मणौ वज्र समुत्कीर्णे रंध्रे मम गति अथवा मम मतिः अल्पा अस्ति अथवा समुद्रस्य विषये उक्तवान् प्रकटितवान् मन्दः अहं कविशः वा अथवा कृतवाग्द्वारे वंशेऽस्मिन् पुरसूरिभिः रघुवंशमहाकाव्यस्य विषये अहं वदन् अस्मि विषयं कः उक्तवान् पूर्वसूरिभिः सूरि नाम पण्डितः इति पूर्वसूरिभिः पूर्वपण्डितैः वाग्द्वारं कृतमस्ति अतः मम गमनं सरलम् अस्ति कदा ज्ञायते कुत्रचित् वर्णनं करोमि कुत्रचित् अहं परिवर्तनं करोमि तावदेव भङ्गं न करोमि कथा अतः तैः तैः स्थापितद्वारं वाक्द्वारम् अहं प्रविशामि सुलभतया प्रविशामि सरलतया रघुवंशकाव्यं रचयामि इति अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्येव अस्ति मे गतिः इति प्रार्थनां कृत्वा स्वविनयं प्रदर्श्य तदनन्तरं सः जन्मशुद्धानामफलोदयकर्मणां क्षितीशानाम् आनाकरथवत्मनाम् इतः आरभ्य पञ्चम षष्ठ सप्तम अष्टम इति श्लोकाः चतुर्षु श्लोकेषु चत्वारः पादाः नाम षोडशपादाः भवन्ति षोडशगुणान् वदति कीदृश अत्र चतुर्षु श्लोकेषु क्रियापदं न भवति क्रियापदं न भवति क्रियापदं कुत्र भवति नवमे श्लोके भवति सः अहम् इति प्रारम्भं करोति कीदृशः अहम् इति उक्तवान् मन्दः अज्ञानी अहम् एतादृशम् अथवा पूर्वसूरिण सूरिभिः कृतवाग्द्वारे प्रवेशं करोमि तादृशः अहं कालिदासः गुणान् वदन् एते गुणाः सन्ति तादृश रघुवंशराज्ञाम् इतिहासं वदामि लिखामि इति अथवा वदिष्यामि लेखिष्यामि इति वदति चत्वारः श्लोकाः रघुवंशराजानः कथं जीवनं कृतवन्तः तेषां गुणाः के अत्यद्भुतश्लोकाः प्रथमश्लोकः वर्तते सोऽहमाजन्मशुद्धानां सः अहं तादृशः अहं कालिदासः शुद्धानां जन्मना एव परिशुद्धाः इति प्रथमगुणम् केषाञ्चन तत्र च नीचजातौ नीच इति तत्र सभ्यपदं नास्ति उच्च जन्मना जायते नीचिपदं किमपि नास्ति जन्मना जायते अतः जन्मना एव पवित्राः रामादयः सर्वेपि रघुवंशराजानः प्रथमगुणः सोऽहमाजन्मशुद्धानां जन्मना एव परिशुद्धः आफलोदयकर्मणां सामान्यतया भर्तृहरिणा एकः श्लोकः उक्तः प्रारभ्यतेन खलु विघ्नमयेन नीचैः प्रारभ्यमुघ्नविघ्ननिहताः विनमन्ति मध्याः विघ्नैर्मुहुर्मुहुरपि प्रतिहन्यमानाः प्रारब्धमुत्तमजनाः न परित्यजन्ति नीच मध्यम उत्तम इति नीचजनाः नीचजनाः नाम अल्पाः इति विषयः
अहम् एतस्य कार्यस्य आरम्भं करोमि, रघुवंशमहाकाव्यं पठामि इति केचन केषाञ्चन चिन्तनं भवति. प्रारम्भं करोमि शुक्रवासरे अथवा मम पुत्रस्य कराटे क्लास् अस्ति, शनिवासरे बान्धवाः आगच्छन्ति, भानुवासरे वाल्मीकि इति चिन्तयामः अभवत् कार्यं. नाम दिनानि कर्तृत्व अहं यदि प्रारम्भं करोमि अनन्तरमेव विघ्नाः आगच्छन्ति इति चिन्तयित्वा प्रारम्भमेव न कुर्वन्ति. केटगिरि अस्ति मध्यमा केटगिरि, आरम्भं कुर्वन्ति, कुर्वन्तः भवन्ति, बुधवासरे आगच्छन्ति, पुनः अग्रिम बुधवासरे आगच्छन्ति, अनन्तरं बुधवासरे कोऽपि आगच्छति इति वदति, वयं वक्तुं शक्नुमः बुधवासरे मम कक्षा अस्ति, गुरुवासरे आगच्छन्तु इति. द्वितीय चलचित्रम् आगतं, बुधवासरे एव गन्तव्यम् इति पुत्रः उक्तवान्, नैव गुरुवासरे गच्छामः इति वक्तुं शक्यते. सामान्य वयं सर्वे सामान्यः, गृहजीवने गृहस्थजीवने एतादृशं भवति एव, अतः वदन्नस्मि, अन्यत् किमपि नास्ति. ज्येष्ठाः श्रेष्ठाः न वयं, गृहेषु एतादृश्यः आपदः भवन्ति इति कारणेन अहं वदन्नस्मि. अतः मध्यमाः किं कुर्वन्ति, प्रारम्भं कुर्वन्ति, कुर्वन्तः कुर्वन्तः मध्ये विघ्नाः आगच्छन्ति. परन्तु उत्तमजनानां स्वभावः कीदृशः इत्युक्ते, प्रारम्भं कुर्वन्ति, आगच्छन्ति विघ्नाः, आगच्छन्ति विघ्नाः, आगच्छन्ति चेदपि पर्यन्तम् अन्तिमक्षणपर्यन्तं कार्यं कुर्वन्तः एव भवन्ति. तादृशाः अत्र कार्यकर्तारः उपस्थिताः. भवतां पुरतः अहं किञ्चित् वक्तुम् अवकाशं प्राप्तवान्, भवता प्रदत्त अवकाशं प्राप्तवान् धन्यम्. तर्हि रघुवंशराजानः आफलोदयकर्मणां, कर्मस्य प्रारम्भं कुर्वन्ति, कार्यं कार्यस्य प्रारम्भं कुर्वन्ति, प्राप्तिपर्यन्तं कुर्वन्ति एव. नाम कार्यस्य आरम्भं कुर्वन्ति इत्युक्ते रिसल्ट् प्राप्ति सिद्धिः. आसमुद्रक्षितीशानां नाम समुद्रपर्यन्तं विद्यमाना भूमिः अस्ति, भूमेः ईशः प्रभवः. अङ्गभङ्ग कलिङ्ग काश्मीर काम्बोज मगध श्रीमुगि इत्यादि राज्याः आसन्, उपषट्शतराज्याः आसन्. बिफोर् इण्डिपेण्डेन्स् संस्थान अङ्ग कलिङ्ग राज्यम्, इदानीं मेन्लेण्ड् राज्यम्, एतद् राज्यं तद् राज्यम् इति वयं वदामः खलु, परन्तु सम्पूर्ण अखण्डभारतमस्ति खलु, भूमिं परितः समुद्राः सन्ति. अतः आ नाम किम्? आ जानुबाहु, जानु नाम इदानीं रामः आजानुबाहुः. वयं यदि एवं तिष्ठामः, मम बाहु एतावत्पर्यन्तं नागतं, जानुपर्यन्तम् एवं तिष्ठति, रामस्य बाहु वयम् अस्माभिः एवं करणीयं, रामस्य आवश्यकता नास्ति, रामः एवं तिष्ठति चेत् रामस्य बाहु पर्यन्तम् आगच्छति. अतः आ नाम तावत्पर्यन्तं, समुद्रपर्यन्तं स्थितां भूमिं परिपालयन्ति. स्वर्गः स्वरव्ययं स्वर्गनाकत्रिदिवत्रिदशालयाः सुरलोकोद्यौ दिवौ द्वे स्त्रियां क्लीबे त्रिविष्टपम् इति अमरकोशे स्वर्गवर्गः इति प्रथमश्लोकः. अतः स्वः अव्ययं स्वर्गः, नाकः त्रिदिवः त्रिदशालयः इति स्वर्गस्य नामानि. स्वर्गः स्वर्गलोकपर्यन्तं रथमार्गः अस्ति. वयं कार्यानेन गच्छामः, कुत्रचित् डेड् एण्ड् भवति, गन्तुं न शक्नुमः. तदनन्तरं गन्तव्यं चेत् पुनः यूटर्न् स्वीकृत्य एवं कृत्वा एवं गच्छतु, अथवा तत्रैव GPS भवति, टर्न् लेफ्ट् टेक् राइट् किमपि वदन्ति. परन्तु एतेषां तत्र भूमेः न, अत्र रथे उपविश्य इन्द्रः वार्तां प्रेषयति, अयि भो रघुमहाराज, अयि भो दिलीप प्रचलति, आगच्छ इति वार्ता आगच्छति. सर्वसिद्धोभूय रथे उपविशति, मनस्सङ्कल्पं करोति, सर्गः पर्यन्तं गच्छति. सिमेण्ट् रोड् न भवति, एवं रोड् न भवति, परन्तु एतेषां रघुवंशराज्ञां मार्गः, रथमार्गः सर्गलोकपर्यन्तं वर्तते. पवित्राः
फलितप्राप्तिपर्यन्तं कर्म कुर्वन्ति समुद्रपर्यन्तं स्थितां इति सर्गलोकपर्यन्तं प्रथमार्गः भवति एतेषां सोहमाजन्मशुद्धानां सोहमाजन्मशुद्धानां आफलोदयकर्मणां आफलोदयकर्मणां ಆಸಮುದ್ರಕ್ಷಿತೀಶಾನಾಂ अग्निकार्यं करणीयम् यज्ञः करणीयः राजभिः अवश्यं अश्वमेधयागः राजसूयः चेत् अश्वमेधयागं करोति चक्रवर्ती चेत् राजसूययागमपि करोति तस्यपूर्णमागः सोमयागः इत्यादि भिन्नभिन्नयागः तदेव न गृहे अपि वैयक्तिकरूपेण अनुष्ठानं क्रियते अग्निकार्यं करणीयं भवति इत्युक्ते यथा विधि शास्त्रे उक्तमस्ति अतः यथा शास्त्रं उत अग्नीनाम् अग्निकार्यं कुर्वन्ति एते कामार्चितार्थिनां कोऽपि याचकः अप्लिकेण्ट्स् नाट् अ बेगर् अथवा बेगर् भवतु याचकः आगच्छति मम कृते भूमिः आवश्यकी मम कृते वस्त्रम् आवश्यकं मम कृते धनम् आवश्यकम् इति पृच्छति अर्थानां कामपूर्तिं करोति एते राजानः किं कुर्वन्ति यः कोऽपि आगत्य यत्किमपि पृच्छन्ति यथा अपराधदण्डानां कोऽपि किमपि अपराधं करोति अपराधस्य उचितं दण्डं ददाति वयम् इदानीं न्यायस्थानेषु पश्यामः सः एकस्य उपरि एकः आरोपणं करोति न्यायवादिनः भवन्ति अस्तु न्यायाधिकारी आगत्य एवम् उपविशति तत्र न्यायस्थाने वादविवादः भवन्ति तदनन्तरं ते तत् सर्वं श्रुत्वा अधिकारी किं वदति वादोपवादान् वादोपवादानां श्रवणानन्तरं मया किं चिन्त्यते इति वदति वा न्यायः कः इत्युक्ते इति वदति वा वादोपवादानां श्रवणानन्तरम् एषः दोषी इति धारितः अतः भारतीयशिक्षास्मृतिम् अनुसृत्य इण्डियन् पीनल् कोड् 306 अनुसृत्य इति वदति नाम कस्मिन् समये मम एवं जातम् अहं तस्य इति तस्य चिन्तनं न शास्त्रे उक्तं भवान् असत्यं वदति चेत् जिह्वायाः कर्तनं करोतु चौरकार्यं करोति चेत् हस्तयोः खण्डनं करोतु महिलायाः उपरि अत्याचारं करोति चेत् मध्यस्तम्भं स्पशानं नीत्वा मध्यस्तम्भे अपराधम् अनुसृत्य दण्डनं कुर्वन्ति भवतु मित्रं भवतु बन्धुः भवतु कोऽपि वा भवतु अपराधं कृतवान् दण्डनं कुर्वन्ति अनन्तरं यथा कालप्रबोधिनां सामान्यदिनेषु किमपि वा भवतु षड्वादने उत्थातव्यमेव पञ्चवादने उत्थाय सर्वं कार्यं करणीयं कार्यम् इत्यादिकं सप्तवादने पुत्रः गच्छति पुत्री गच्छति अष्टवादने पतिः सिद्धः भवति किमभवत् मम बेग् सिद्धं वा पत्न्यः अपि अस्ति सपादाष्टवादने त्वरया गन्तव्यमेव सिद्धता करणीया वा एतदर्थं किं करणीयं प्रातःकाले उत्थापनं परन्तु शनिवासरे रविवासरे विरामः अतः अस्मिन् दिने अहम् अष्टवादनपर्यन्तं बहु तिष्ठामि दशवादने तिष्ठामि भानुवासरे पत्रं भवति अत्र कालप्रबोधिनां प्रतिदिनं यस्मिन् समये उत्थातव्यं तस्मिन् दिने एव उत्तिष्ठन्ति स्म अहं महाराजः अस्मि यदा आवश्यकं तदा निद्रां करोमि यदा आवश्यकं तदा उत्तिष्ठामि न शक्यते यथा कालप्रबोधिनां राज अस्माकं चिन्ता नास्ति महाराज्ञं बहुविधनियमः कदा चिन्तनं करणीयम्
कदा अनुष्ठानं करणीयं कदा भोजनं करणीयम् इति नियमः भवति बहुविधनियमः तेषां टैम् टेबल् भवति समयसारणी भवति रात्रिषु कच्चिन्नैक कच्चिन् मन्त्रयसेनैकः कच्चिन् बहुभिः सह रामः भरतं पृच्छति नयन किं भरत आर् यु थिङ्किङ्ग् एलो आर् कः एव मन्त्रयसे वा चिन्तनं करोति वा अथवा अनेकैः न मन्त्रयसे खलु उत्थाय अधिकव्यवहारविषये चिन्तनं करोति वा मध्यरात्रिषु सम्यक् निद्रा भवति एकवादने द्वादशवादने एवंविध नियमाः भवन्ति तेषाम् अतः यस्मिन् समये उत्थातव्यं तस्मिन् समये एव उत्तिष्ठन्ति केवलं चतुष्घण्टा एव निद्रणं निद्रा महाराज सत्यं तेषां नियमः अतः प्रथमविषयः शास्त्रविधिं शास्त्रमनुसृत्य यज्ञकार्याणि कुर्वन्ति ये केऽपि याचकाः सन्ति ते इच्छन्ति अनन्तरम् अपराधमनुसृत्य दण्डं गृह्णन्ति समये उचितसमये यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनां त्यागाय संवृतार्थानां सत्याय मितभाषिणां शिशूणां प्रजायै गृहमेधिनां एते राजानः प्रजाभ्यः जनेभ्यः धनं स्वीकुर्वन्ति टेक्स् भवन्तः ददत् प्रष्टुं शक्नुमः पाठशालायां सम्यक् नास्ति चेत् मार्गे सम्यक् नास्ति चेत् जलं न आगच्छति चेत् विद्युत् नास्ति चेत् प्रष्टुं शक्नुमः किमर्थं वयं टेक्स् बलिं दद्वन् ददतः स्मः बलि इति बलि कियत् कियता प्रमाणेन दातव्यम् इत्युक्ते बलिषड्भागमुद्धृत्य इति रघुवंशे उक्तवान् बलि इत्युक्ते पशोः बलि इति बलिषड्भागं नाम टेक्स् इति प्रत्येकस्य पदस्य वर्तते नाम भवान् यत् सम्पादयति यावत् सम्पादयति तस्मिन् सम्पादने षड् भागं 1/6 तत् दातव्यमेव इदानीं गवर्नमेण्ट् कृते दद्मः पुरातनकाले राजा स्वीकरोति स्म तर्हि किमर्थं भवान् जनेभ्यः स्वीकरोति इत्युक्ते राजानः किमर्थं स्वीकुर्वन्ति इत्युक्ते जनानां कृते दानं कर्तुमेव सौकर्याणि उत्तममार्गाः आवश्यकाः उत्तमदीपाः उत्तमसौकर्याणि आवश्यकं वा नाम दानं कर्तुमेव संहृत अर्थानां जनेभ्यः स्वीकुर्वन्ति एकत्र वदति सहस्रगुणम् उत्सृष्टुम् आदत्तेः रसं ब्रवीन् सूर्यः समुद्रे स्थितजलं स्वीकरोति खलु समुद्रे स्थितजलं घनीभूय किमर्थं स्वीकरोति इत्युक्ते सूर्य पुनः सहस्रगुणं इतोपि अधिकं वर्षरूपेण दातुमेव सूर्यः स्वीकरोति इति राजानः अपि जनेभ्यः धनं स्वीकुर्वन्ति पुनः तेषां कृते भाषिणाम् अधिकतया भाषणं न कुर्वन्ति तत्र यदि वयम् अधिकतया भाषणं कुर्मः कदाचित् असत्यम् आगच्छेत् अधिकं वदामः किञ्चित् कालानन्तरम् अहम् एवं कृतवान् इति वदामः अथवा अहं कदापि एवं न कृतवान् इति वदामः किमर्थं किञ्चित् भाषणं मित अमित परन्तु रघुवंशराजानः सत्यपालनं कर्तुम् एव मितभाषणं कुर्वन्ति यशसे विजिगीषूणां मम पुत्री सम्यक् पठति बहु सम्यक् पठति बहु सम्यक् ज्ञानमस्ति प्रतिभा अस्ति अङ्गीकुर्वन्ति वा पाठशालां गत्वा मम पुत्री पञ्चमकक्षां पठति परन्तु इदानीं षष्ठकक्षां प्रेषयन्तु अथवा सप्तमकक्षां प्रेषयन्तु पृच्छन्ति षष्ठकक्षाप्रवेशः वा एण्ट्रन्स् फार् सिक्स्त् क्लास् आफ् फिफ्त् क्लास् पञ्चमकक्षा न आवश्यकता नास्ति उत्तमबालिका शार्ट् पर
परीक्षायाः आवश्यकता नास्ति अङ्गीकुर्वन्ति वा परीक्षा नाम युद्धरङ्गे प्रविश्य जयः प्राप्तव्यः पट्टिका प्राप्तव्या मार्क्स् लिस्ट् प्रमाणपत्रं प्राप्तव्यं सो सो अतः राजा भूत्वा किं करणीयं भारतदेशस्य प्रधानमन्त्री अभवत् नरेन्द्र मोदी महोदय दिल्लीनगरे एव स्थित्वा अहं तत्रैव तिष्ठामि न देशे एव पर्यटनं न एकस्य राज्यस्य मन्त्री भूत्वा भवता देशं परितः राज्यं परितः विद्यमानदेशेभ्यः सर्वत्र पर्यटनं करणीयं तत्र विद्यमानजनानां मानस पूर्वमपि बहवः आगतवन्तः शस्त्रचिकित्सां कर्तुं भार्यया विहारं कर्तुं यद्यपि अप्रस्तुतविषयः तथापि अन्यथा मा चिन्तयन्तु अस्मिन्नेव रघुवंशमहाकाव्ये भवन्तः यदि प्रथमः दिलीपः इत्युक्तवान् दिलीपस्य पुत्रस्य रघुमहाराजस्य विषये वयं पठामः आश्चर्यं भवति रघोः जैत्रयात्रा इति पाठः अस्ति तत्र रघोः जैत्रयात्रा इति रघोः जैत्रयात्रा रघुमहाराजः सिंहासने उपविशति तदनन्तरम् उत्थाय प्राग् दिशि गच्छति पूर्वस्यां दिशि गत्वा तत्र राजान् कथं नीयते अनन्तरं दक्षिणस्यां दिशि उत्तरस्यां दिशि प्राच्यां दिशि अनन्तरम् उपरि नाम स्वर्गलोकं गच्छति अनन्तरं पातालोकं गच्छति अनन्तरं पर्वतस्य उपरि गच्छति हिमालयपर्वतप्रान्तं गच्छति गच्छति लेच्छानन्तरूपं तत्र नदी अवतीर्य गच्छति सर्वत्र गच्छति कुत्रापि तत्र लिखति महेन्द्रनाथस्य भूम् जहार मेदिनी महेन्द्रनाथस्य जहार मेदिनी महेन्द्रनाथेन सह युद्धं करोति भवति पुनः तां भूमिं तस्मै एव ददाति अमेरिकादेशम् आगतवान् नरेन्द्र मोदी महोदय अथवा ओबामा एव सः न स्वीकरोति परन्तु अत्र स्थितान् सर्वान् अतः यशसे कीर्त्यर्थं मया दशमकक्ष्या पास् करणीयमेव उत्तीर्णता प्राप्तव्या एव तदर्थं परीक्षा लेखनीया कीर्त्यर्थं जैत्रयात्रां कुर्वन्ति अनन्तरमस्ति व्रजायै गृहवेदिनां किमर्थं गृहस्थाश्रमं स्वीकुर्वन्ति इत्युक्ते सन्तानार्थं प्रथमविषयः अस्ति सन्तानं सन्तानं प्राप्तमेव विवाह गृहस्थाश्रमं प्राप्तम् इतोपि एकः श्लोकः एव तेषां गुणाः वर्तन्ते पदं मात्रमेव उक्त्वा अहं समापयामि रघुवंशराजानां विषये शैशवेभ्यस्तविद्यानां यौवने विषयेषिणां वृत्तीनां योगेनां ते तन् त्यजाम् अस्माकं दशाः भवन्ति मानवजीवने प्रथमदशा द्वितीयदशा तृतीयदशा एव भवति प्रथमदशा का बाल्यदशा शैशवदशा इति वदन्ति सामान्यतया टु डिकेट्स् नाम विंशतिवर्षाणि इति वक्तुं शक्नुमः तत्र किं करणीयम् चिन्तनं करणीयं वा पुत्र्याः विवाहविषये चिन्तनीयं वा आगामि सोदर्याः विषये विवाहचिन्तनं करणीयं वा ज्ञानार्जनं करणीयं सर्वविषयाणां सङ्ग्रहं यदा कुत्र पठनं साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः इति भर्तृहरिणा उक्तम् पूर्वकाले गुरुकुले पठन्ति स्म खलु दण्डिमहाकविः वदति किं महोदय वक्तुं शक्यते खलु गुरुकुले किं किं पठ्यते गुरुकुले गत्वा पूर्वतनकाले पठन्ति स्म इदानीम् अस्माकं सीमा अस्ति अहं पञ्च पेपर्स् एतदेव पठामि दण्डिराजकुमाराः गुरुकुलं प्रविश्य सकलभाषापाण्डित्यं समस्तभाषालिपिशास्त्रं काव्यनाटक आख्यानक आख्यायिकेतिहासचित्रकथासहितपुराणगणनैपुण्यं तर्कमीमांसादि समस्तशास्त्रनिकरचातुर्यं कौटिल्यकामन्तकीयादिनीतिपटलकौशलं कपटकला प्रौढत्वं मातङ्गतुरङ्गादिवाहनारोहणपाटवं सङ्गीतसाहित्यादिमनोहारित्वं वीणाद्यशेषवाद्यदाक्ष्यं तत् आचार्येभ्यः सैन्स् टीचर् मेथ्स् टीचर् एवमेव भवति खलु
तत् आचार्येभ्यः सम्यक् दत्वा कृत्येषु अनवसं तं कुमारनगरं निरीक्ष्य महीवल्लभः सः राजहंसः अहं शत्रुजयदुर्लभः इति आनन्दं वदन्ति. अत्र गत्वा अष्टवर्षाणि स्थित्वा भिन्न भिन्न विषयेषु नैपुण्यं प्राप्नुवन्ति. शैशवावस्थायां करणीयम्. अतः रघुवंशराजानः बाल्यावस्थायां सर्वविषयाणाम् अभ्यासं कृतवन्तः, गृहस्थाश्रमं स्वीकृतवन्तः. तदानीम् इच्छापूर्तिः, विहारं विहार करणीयः, सपन् पुत्र्याः पुत्रस्य जन्म, पुत्र्याः जन्म, तेषां सन्तानाभिवृद्धिः, उद्योगकरणं, धनसम्पादनं, गृहनिर्माणं, विषयेषिणां वार्धके अष्टपञ्चाशत् वर्षाणि कार्ये अमेरिकादेशे चिन्ता नास्ति, 70 years, 80 years कार्यं करोतु, परन्तु 58 years इदानीं किञ्चित् वर्धितं 60 years. अनन्तरमपि अहं कार्यं करोमि, अहम् उद्योगं करोमि, न, अनन्तरस्तरीयं का स्थितिः भो? इदानीम् अभवत् वार्धके मुनिवृत्तीनां, मुनयः कथं जीवनं कुर्वन्ति? प्रशान्तजीवनं, दैवध्यानं, सेवाकार्यक्रमाः, सेवाकार्यक्रमः करणीयः. अतः तादृशजीवनं यापयन्ति. योगेनान्ते अन्तिमगुणः, योगेनान्ते तन्त्यजाम् कथं वयं बाहुबली प्रथमं दृष्टवान्, द्वितीयं वर्षत्रयम् अभवत् इतोपि न गतं, तत् अदृष्ट्वा एव मम मरणं भविष्यति वा? मम पुत्रस्य पुत्री इदानीं द्वादश इण्टर्मीडियट् इञ्जिनियरिङ्ग् पठति, पुत्रं वदामि विवाहं करोतु, अहं द्रष्टुमिच्छामि, परन्तु अदृष्ट्वा एव पौत्र्या ग्राण्ड् डाटर् एव मरणं प्राप्नोमि वा? अथवा सा मैसूर्पाक् गुलाब् जाम् कृतवती मम सुषा, तत्र खादित्वा एव मम मरणं भवति वा? एतद् वा योगेनान्ते तनुत्यजाम्. योगशास्त्रं योगं कुर्वन्तः यमनियमासनप्राणायाम प्रत्याहारध्यानधारणसमाधि शास्त्रम् अधीत्य तत् अभ्यासं कुर्वन्तः एव अनायासेन मरणम्, अनायासेन मरणं विना दैन्येन जीवनम् इति भारतीयानां शास्त्रम्. अन्ते तनुत्यजाम्. अतः रघुवंशराजानः बाल्यावस्थायां विद्याभ्यासं कुर्वन्ति स्म, ज्ञानार्जनं कुर्वन्ति स्म, यौवने सर्वविषयाणाम् इच्छाः पूरीकुर्वन्ति स्म. वार्धके वार्धक्यकाले मुनयः यथा सामान्यजीवनम्, उत्तमजीवनं, प्रशान्तजीवनं, आध्यात्मिकजीवनं, सेवासमर्पितजीवनं कुर्वन्ति स्म, तथा जीवन्ति स्म. अन्ते योगशास्त्रं योगेन त्यजन्ति स्म, तथा जीवनम्. इतोपि एकपदं मात्रमेव अस्ति, रघूणामन्वयं वक्ष्ये तत्रैव स्थगयामि. पञ्चमे श्लोके आरम्भं कृतवान् किं? सः अहं, तादृशः अहं, रघूणाम् अन्वयं वक्षे, एतादृश षोडशगुणाः मया उक्ताः, पूर्णानां रघुवंशराज्ञाम् अन्वयम्, अन्वयं नाम वंशम्, इदानीं वक्ष्ये इति वदामः. योगेनान्तेतनुत्यजाम् रघूणामन्वयं वक्ष्ये, रघूणामन्वयं वक्ष्ये, रघूणामन्वयं वक्ष्ये, तनुवाग्विभोऽपि सन् तत्पुरैः कर्णमागत्य चापलाय प्रचोदितः इति. भवन्तः एकं प्रश्नमिच्छन्ति, भवन्तः वदन्तु, रघुवंशमहाकाव्यं कष्टमस्ति वा सरलमस्ति वा? परम्परा अस्ति, परन्तु अहं वक्तुम् इच्छामि संस्करणम् अत्यन्तं कठिनं नास्ति. भाषा भिन्न अस्ति, कुत्रचित् अस्ति, तथापि वक्तुं शक्नुमः. परन्तु रघुवंशमहाकाव्यं, वाल्मीकिरामायणमहाकाव्यम् अत्यन्तसरलश्लोकः, किञ्चित् प्रयत्नं कुर्मः अवश्यं पठितुं शक्नुमः. कृपया मा त्यजन्तु, कारणम् इदानीं प्रथमसर्गे दशश्लोकाः अपि न पठितः. रामचन्द्रस्य वर्णनं भवति, कति वर्षाणि भो? दश षष्टिसहस्रवर्षाणि दशरथमहाराजस्य आयुः.
इयर्स् सः जीवितवान् दशरथ महाराज. अनन्तरं नवसहस्रवर्षाणाम् अनन्तरं रामः 9000 इयर्स्. कीर्ति कथा अस्ति. दिलीपस्य पुत्रः रघु, रघोः पुत्रः अजः, अजस्य पुत्रः अज, महाराजस्य पत्नी इन्दुमती, इन्दुमती स्वयंवरः इति एक चाप्टर्. अद्भुतम्. इन्दुमती स्वयंवरः अत्यन्तं रोचते. अनन्तरं दिलीपस्य पत्नी सुदक्षिणा, इदानीं द्वितीयसर्गे आगच्छति. दिलीपस्य पत्नी सुदक्षिणा विवाहः भवति, महान् कालः भवति, सन्तानं नास्ति. किमर्थं नास्ति? बाधाम् अनुभवति. गुरोः वसिष्ठस्य आश्रमं गच्छति. तत्र 20 श्लोकाः. वसिष्ठस्य आश्रम गमन समये बहुविधवर्णनं, प्रकृतिवर्णनं, आश्रमवर्णनं, मृगयावर्णनम्, अत्यद्भुतवर्णनं. संस्कृतमहाकवीनां स्पर्शनं कुर्मः, पठनं कुर्मः. प्रकृतिवर्णनं, प्रकृति आराधनम् अद्यतनबालानां कृते वक्तव्यमस्ति. अमेरिकादेशे सर्वत्र प्रकृति आराधनं भवति इति अहं विश्वसि. वृक्षाणां वृक्षाः वृक्षाः सर्वत्र दृश्यन्ते. कविकुलगुरोः अग्निदीपशिखा, कालिदासस्य कालिदासमहाकवेः रघुवंशमहाकाव्यस्य काव्यं तु वयं पठितुं शक्ताः. एकवर्षं भविष्यति. एक प्रतिदिनम् एवम् उपविशामः, सार्ध एकघण्टा अथवा एकघण्टा दशश्लोकः. दशश्लोकेन पठितः. अतः प्रयत्नं कुर्मः, स्वयं पठितुं शक्नुवन्ति. अनन्तरम् आगच्छामः. अत्र विद्यमानाः सर्वेपि संस्कृतभारत्याः कार्यकर्तारः. आदरः वर्तते. एकनिमेषे समापयामि. समाजे महान् आदरः अस्ति. ते बहिः नागच्छन्ति. The world is destroyed not because of the bad people's violence, because of the silence of good people. कार्यमस्ति साधुजनानां बहिः आनयामः. भवान् उत्तमः अस्ति, परन्तु सुखासने उपविश्य परमवैभवस्थितिं चिन्तयति. राष्ट्रस्य परमवैभवः भवतु. भरतमाता रक्तगच्छत सिंहासने विराजमाना भवतु. गृहे मातिष्ठतु, बहिः आगच्छतु. मध्ये निवसति. भवान् वर्जीनिया गत्वा शिबिरं चालयति. भवान् सुभाषितान् जानाति. सुभाषितानाम् अध्ययनं करोतु. ललितासहस्रनाम पारायणमण्डली अस्ति. तत्र गत्वा श्रीमाता श्रीमहाराज्ञी स्पष्टतया उच्चारणं, दोषयुक्तं, निर्दिष्टं वक्तव्यम्. विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु. कति जनाः वदन्ति भूतभव्य भवत्प्रभु, भूतभव्य भवत्प्रभु, भूतकृत् भूतभृद्भावो. अमरकोशस्य अध्ययनं कुर्मः. एतदर्थं प्रप्रथमकार्यम् अस्ति संस्कृतसम्भाषणं. वदामः एकवारं. मम नाम, वदन्तु. मम नाम. मम नाम. भवतः नाम. भवतः नाम. भवत्याः नाम. भवत्याः नाम. किम्? किम्? एषः. एषः. सः. सः. एषा. एषा. सा. सा. कः? कः. का? का. एतत्. एतत्. तत्. तत्. किम्? किम्? अत्र. अत्र. तत्र. तत्र. कुत्र? कुत्र. सर्वत्र. सर्वत्र. एकत्र. एकत्र. अन्यत्र. अन्यत्र. अस्ति. अस्ति. नास्ति. नास्ति. आम्. आम्. न. न. अस्तु. शुभमध्याह्नं. शुभसायं. शुभरात्रिः. नमस्कारः. नमस्कारः. पुनर्मिलामः. पुनर्मिलामः. राम राम. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. शान्ति शान्ति शान्तिः. शीघ्रमेकं चित्रं स्वीकृत्य गच्छामः. समयः जातः. तत्र प्रायः शीघ्रम् आगच्छति चेत् हास्यताम् सर्वं न.
सर्वे उपविशामः ओ एवं वा एवं चेत् सौकर्यं भवति सर्वे किन्तु न सप्तजनाः प्रत्यक्षप्रसारेण दृश्यन्ते इदानीं सर्वे न आगच्छन्ति एव किञ्चित् लाइव अप एकनिमिष देवालय गन्तव्यं वा महोदय महोदय भवनस्य विषये वक्तुं शक्नुमः वा अत्र गूगल् हेङ्ग् औट् मध्ये वक्तुं शक्नुमः वा प्रत्यक्षप्रसारेण किमपि वक्तुं शक्नुमः चेत् इदानीं मास्तु महोदय हेङ्ग् औट् मध्ये सन्ति चत्वारः जनाः सप्तजनाः इदानीं लैव् मध्ये किमपि वक्तुं शक्नुमः चेत् नमो नमः महोदय एषः नटेश् महोदयः संस्कृतभारत्याः अध्यक्षः अमेरिकादेशस्य संस्कृतभवनविषये किमपि वक्तुं शक्नुमः महोदय तदर्थं उपविंशतिः प्राप्य तत्र संस्कृतकार्यालयं शास्त्रपाठशाला अपि
किमर्थं मम अत्र उद्देशः अस्ति तदर्थं मिलियन् डालर् यावत् आवश्यकं तदर्थं निधिसङ्ग्रहणविषये वयम् इदानीं प्रवृत्ताः सन्ति तदर्थं यथाशक्ति भवद्भिः सहायं कर्तुं इति प्रार्थये नमस्ते महोदय।